इदं बलं मया देव स्थापितं पुरतो तव तेन मे सलावाप्तिर्भवेत् जन्मनि जन्मनि हरिरन्नगर्भगर्भस्तमेमबीजं विभावसो अनन्तमण्डलमत शान्तिं प्रयच्छ मे प्रवदक्षिणां निवेदयामि आग्नेय कलशादीतात्रि सकलदेवदेवताभ्यो नमो नमः आवाहनम् आसनान्ते पादयो पाद्यमस्तयो अर्घ्यमुखे आचमनीयं सर्वाङ्गे स्नानीयमथ पञ्चामृतम् पञ्चामृत स्नानान्ते शुद्धोदक स्नानान्ते इदं लेपनं चन्दनम् अभिरचूडम् अक्षतानि यवान्तिलान् पुष्पाणि नानापरिमलद्रव्याणि निवेदयामि आग्नेय कलशादीतात्रि सकलदेवदेवताभ्यो नमो नमः वस्त्र वस्त्रं सुजातो ज्योतिकाशः सर्ववरुदमा सदसौ भासोऽग्ने विश्वरूपगो संभयस्य विभावसो आग्नेय कलशादीतात्रि तिमीले के खाएको तिमीले के खाएको छानु रोटी खाएको नैऋत्य कलशादीतात्रि सकलदेवदेवताभ्यो नमो नमः आवाहनम् आसनं पादयो पाण्डिजलम् हस्तयो अर्घ्यजलं मुखे आचमनीयं जलं सर्वाङ्गे स्नानीयमथ पञ्चामृतम् पञ्चामृत स्नानान्ते शुद्धोदक स्नानम् अथ वस्त्रं निवेदयामि वस्त्रं यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि इदं लेपनं चन्दनम् अभिरचूडम् अक्षतानि यवान्तिलान् पुष्पाणि नाना परिमलद्रव्याणि